योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम शांति शांति शांति। परम श्रद्धेयाः परम पूज्याः अनवरत स्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथम ज्योतिर्लिंगाः भगवन्तः श्री सोमनाथचरणाः भगवन्तः पुराण पुरुषोत्तमाः भगवन्तः रसराजप्रभवः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासंगिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषासमुपासकाः रसिकाः भावुकाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन अद्य पुनरेकवारं वैशाखमासे कृष्णपक्षे तृतीयायां गुरुवासरे एतदनुसारं मईमासस्य 15 दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासंगं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारम् अस्माभिः स्वजीवनं मङ्गलं कर्तुं मङ्गलाचरणपूर्वकम् एतस्याः यात्रायाः शुभारम्भः विधीयते। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः श्रीमच्छङ्कराचार्याः स्वगुरुं गोविन्दपादाचार्यं नत्वा विवेकचूडामणिरिति प्रकरणग्रन्थस्य प्रणयनं कुर्वन्ति रचयन्ति। अत्र अस्माभिः भ्रमनिवारणं कथं कर्तुं शक्यते तदर्थं विविधान् उपायान् निरूपयन्ति भगवत्पादाः। तत्र तमोद्वाभ्यां रजस्सत्त्वात् सत्त्वं शुद्धेन नश्यति तस्मात् सत्त्वमवष्टभ्य स्वाध्यासापनयं कुरु। एतस्य पद्यस्य उपसंहारपूर्वकम् अग्रिमस्य पद्यस्य अस्माभिः स्वादः आस्वादनीयः वर्तते। तर्हि भगवत्पादानाम् इदम् एकं वचनं यत् तस्मात् सत्त्वम् अवष्टभ्य।
यदि आश्रयः कर्तव्यः अस्ति चेत् सत्त्वगुणस्य आश्रयः कर्तव्यः। यदि आश्रयः कर्तव्यः अस्ति चेत् कस्यचित् महापुरुषस्य आश्रयः कर्तव्यः। अन्याश्रयो न कर्तव्यः, कर्तव्यो महदाश्रयः। इदमपि वचनं वर्तते आचार्यचरणानाम्। अन्याश्रयो न कर्तव्यः, कर्तव्यो महदाश्रयः। यथा सेवनीयो महावृक्षः फलच्छाया समन्वितः, यदि दैवात् फलं न स्यात् छाया केन निवार्यते। तर्हि अत्रापि भगवत्पादाः कथयन्ति तस्मात् सत्वम् अवष्टभ्यः, अर्थात् सत्वगुणस्याश्रये स्थित्वा भ्रमनिवारणं भ्रमात् निवृत्तिः कदा भविष्यति इति त्वमपि न ज्ञास्यसि। अयम् एकः प्रभावः वर्तते सत्वगुणस्य। कारणं सत्वात् संजायते ज्ञानं, सत्वगुणेन ज्ञानं भवति। अतः वर्तमानकाले बह्वीनां समस्यानाम् इदमेकं समाधानं वर्तते। यदि कश्चित् विचारयति वा यदि काचिद् विचारयति, मातॄणां पितॄणां कदाचिदयम् एकः प्रश्नः भवति यद् मम बालकः किमर्थं न पठति, किमर्थं विद्या स्थिरा न भवति, कथम उत्तमं परिणामं न प्राप्नोति। तर्हि तस्य एकमेव कारणं वर्तते सत्वगुणस्य अभावः। भगवता भगवद्गीतायां प्रोक्तमस्ति यत् सत्वात् संजायते ज्ञानम्। चिरन्तनं ज्ञानं यदि प्राप्तव्यम् अस्ति चेत् तदर्थं तु सत्वगुणः आवश्यकः अस्ति। यदा यदा वयं सत्वगुणे भवामः तदा तदा यदि पठामः चेत् तद् ज्ञानं स्थिरं भवति। अस्माभिस्तु यदा कदापि उपविश्य अध्ययनं क्रियते, अस्माभिर्नाम वर्तमानछात्रैः, किन्तु प्रथमः प्रयासः कर्तव्यः अस्ति चेत् सत्वगुणाय प्रयासः कर्तव्यः, न तु ज्ञानाय। सत्वगुणेन ज्ञानप्राप्तिः स्वतः भविष्यति, किन्तु मनः चञ्चलमस्ति, शरीरे विचारे रजोगुणः अस्ति, कुत्रचित् तमोगुणः वर्तते। पश्चात् यदि सः बालकः वा सा बालिका अध्ययनाय स्थास्यति चेत् तद् ज्ञानं चिरं न स्थास्यति। मात्रा विचार्यते, पित्रा विचार्यते यद् अयं बालकः पठति वा इयं बालिका पठति, किन्तु मात्रा पित्रा वा तद् न विचार्यते यद् इदानीम् अयं बालकः सत्वगुणे अस्ति, रजोगुणे अस्ति वा तमोगुणे अस्ति। अतः भगवत्पादे इदं समाधानं दत्तम्। अत्र स्वाध्यासापनयं कुरु इत्यस्य एकः अर्थः भवति अज्ञानात् निवृत्तो भव। तर्हि अज्ञानात् निवृत्तिः कदा भवति, अज्ञाननाशः कदा भवति? तर्हि उक्तं तस्मात् सत्वम् अवष्टभ्य। पुराकाले छात्राः गुरुकुले उषित्वा अपठन्। तर्हि किमर्थं तस्मिन् समये विद्या चिरन्तना आसीत्, ज्ञानं चिरन्तनमासीत्, सर्वेपि ज्ञानिनः आसन्? द्वे कारणे मुख्ये स्तः। एकं कारणमस्ति गुरुकुले वासः, गुरुकुलं च भवति वने। एवं च श्रीमद्भागवत महापुराणे 11 स्कन्धे भगवता श्रीकृष्णेन उद्धवम् उद्दिश्य उक्तं वर्तते यद् वने तु सात्विको वासः। ऋषयः मुनयः वने अवसन्। अतः वने स्थित्वा सत्वगुणः स्वतः एव
आयाति, न केवलम् आयाति अपि तु तिष्ठति। एवं च द्वितीयं कारणमासीत् महापुरुषाणां सङ्गमः, सततं गुरुचरणानां सान्निध्यम्। गुरुकुले स्थित्वा पठनीयं नाम छात्राः वारं वारं यत्र गुरुः निवसति तत्र आगत्य पृच्छन्ति काचित् सेवा अस्ति। यदि गुरुः न कथयति चेदपि छात्राः तत्र गुरूणां यत् सेवाकार्यं भवति तत् ते निष्ठया कुर्वन्ति स्म। अतः तेनापि सत्त्वलाभः। गुरवः सत्त्वगुणे भवन्ति, शास्त्रोपासकाः सत्त्वगुणे भवन्ति। तर्हि वने निवासः आसीत्, पुनश्च महापुरुषाणां सन्निधौ तेषां निवासः आसीत् इति कृत्वा ज्ञानलाभः स्वतः एव भवति। छात्राः अपि न विचारयन्ति यत् कदा इदं ज्ञानं मयि आगतम्, अहं न जानामि मया अयं श्लोकः कदा कण्ठस्थीकृतः। अस्माभिरपि तथा अनुभूतं वर्तते यत् बहवः श्लोकाः तादृशाः सन्ति ये श्लोकाः कदापि अस्माभिः कण्ठस्थी न कृताः, स्वयमेव कदा कुतः केन प्रकारेण समागताः एवं च आगत्य स्थिताः इति न जानीमः। कारणं वातावरणं, वनस्य वातावरणम् एवं च सद्गुरोः प्रभावः। आभ्यां द्वाभ्यां सर्वाण्यपि कार्याणि बहु सरलानि भवन्ति। तर्हि यत्र भगवत्पादैः पुनः उक्तं यथा यथा सत्त्वगुणस्याभिवृद्धिर्भवति तथा तथा वासनानां क्षयः भवति। कदाचित् अग्रे गत्वा पुनः काश्चन वासनाः भवन्ति चेत् ताः सर्वाः अपि वासनाः सात्विक्यः वासनाः भवन्ति। एवं च सद्गुरौ अस्माकं निष्ठा भवति, परमात्मनि अस्माकं दृढः अनुरागः भवति। एवं च एका भक्तिः भवति, गुरुभक्तिर्भवतु वा विभुभक्तिर्भवतु, किन्तु सा परमप्रेमरूपा अमृतस्वरूपा च। तर्हि यदा सात्विकभावः आगच्छति तदानीं प्रेम पराकाष्ठायां भवति। एवं च सा प्रेम्णः पराकाष्ठा एव भक्तिः इति देवर्षि नारदः भक्तिसूत्रे निगदति। एवं च समर्पणभावेन सन्तुष्टेन मनसा यदस्माकम् इष्टम् अस्ति, यत्र अस्माकं श्रेयः अस्ति तत्रैव अस्माकं प्रवृत्तिः भवति। मनुष्यः यस्मिन् गुणे भवति अर्थात् सत्त्वगुणे भवति चेत् सात्विक्यः प्रवृत्तयः एव भवति, स्वतः भवति। पश्चात् गुरुकुले छात्रः वसति चेत् छात्राय कथनीयं न भवति यत् प्रातःकाले ब्रह्ममुहूर्ते जागरणं कर्तव्यं। छात्राय कथनीयं न भवति यद् इदानीं सन्ध्यावन्दनस्य कालः अस्ति, त्वं सन्ध्यां कर्तुम् उपविश इति वक्तव्यं न भवति। नगरे ग्रामे वा छात्रालयः भवति चेत् तत्र पुनः दण्डं गृहीत्वा वक्तव्यं भवति, प्रातःकालः सञ्जातः, जागृताः भवन्तु, सन्ध्यावन्दनादीनि कर्माणि कुर्वन्तु। तथापि न कुर्वन्ति। ग्रामस्य प्रभावः, नगरस्य प्रभावः, रजोगुणस्य प्रभावः, अर्थात् वने तु सात्विको वासः। तर्हि वने स्थित्वा, उपवने स्थित्वा, प्राकृतिके वातावरणे स्थित्वा, प्रकृतौ स्थित्वा अस्माभिः सत्त्वगुणानुभवः अनुभूयते, तस्य अनुभवः भवति। तर्हि एवं प्रकारेण बहु सूक्ष्मबुद्ध्या तस्य वातावरणस्य, तस्य महापुरुषस्य, तस्य सद्गुरोः, तेषां ग्रन्थानाम् एकः सूक्ष्मः प्रभावः अस्मासु पतति, तस्य ज्ञानं नास्ति, इदानीमपि वयं न जानीमः। भवतु वयं ग्रन्थान् न पठामः, किन्तु तथापि यत्र अस्माकं निवासः अस्ति तत्र बहवः सद्ग्रन्थाः सन्ति, धर्मग्रन्थाः सन्ति, शास्त्राणि सन्ति।
चेदपि एकं वातावरणं निर्मितं भवति। बहिस्तात् कश्चिदागच्छति चेत् सः अनुभवति यदत्र किमस्ति तद् न जाने, किन्तु शान्तिः प्रतीयते, शान्त्याः अनुभवः भवति, सात्विकतायाः अनुभवः भवति, निर्मलतायाः अनुभवः भवति। अत्र निश्चलता अस्ति, निष्कपटता अस्ति। तर्हि तत्र किम् अस्माकं प्रभावः न। यद् वातावरणमस्ति, यत्र सद्ग्रन्थाः सन्ति, यत्र कस्यचित् साधना आराधना उपासना वा अस्ति, सन्ध्यावन्दनादीनि कर्माणि यदि प्रतिदिनं तस्मिन् स्थाने तानि कर्माणि भवन्ति, तेन कारणेन वातावरणे एकं परिवर्तनम् अनुभूयते। सर्वेषु स्थानेषु एतादृशः अनुभवः न भवति। तर्हि कथनस्य इदं तात्पर्यं वर्तते यत् तस्मात् सत्वमवष्टभ्यः। यदि प्रयत्नः वर्तमानकाले कर्तव्यः अस्ति, यदि माता इच्छति मम बालकः पठेत्, यदि पिता इच्छति मम बालिका पठेत्, चेत् ज्ञानाय वारं वारं न कथनीयम् अस्ति। मात्रा पित्रा एकः एव प्रयासः कर्तव्यः भवति यद् अयं बालः यत्र निवसति तत्र अधिकाधिकं सत्वगुणस्य स्थितिर्भवतु, सत्वगुणस्य निर्माणं भवतु। सात्विकतायाः आविर्भावः कथं भवति तदस्माभिः चिन्त्यं, पश्चात् तु ज्ञानं स्वतः भवति। प्रातःकाले उत्तमं वातावरणं भवति, पश्चात् सहजतया सूर्योदयः भवति, सहजतया कमलानि विकसितानि भवन्ति। अस्माभिः कदापि एतद् नानुभूतम्, अस्माकं मनसि एतादृशः कदापि विचारः नागतः यत् किमर्थं सायङ्काले कमलस्य विकासः न भवति, प्रातःकाले एव भवति। किमर्थं प्रातःकाले एव मधुरं वातावरणम् अस्माभिः अनुभूयते, मध्याह्ने रात्रौ च तादृशं प्राकृतिकं वातावरणं नानुभूयते। कदापि एतादृशः प्रश्नः न सञ्जातः। ऋषिभिः मुनिभिः उक्तं वर्तते यत् प्रातःकालः अर्थात् सात्विककालः, प्रातःकाले सत्वगुणः अस्ति इति कृत्वा तस्य कालस्य तस्य समयस्य महत्त्वम् अस्माभिः अनुभूयते। मध्याह्नकाले रजोगुणः भवति, रात्रौ तमोगुणः भवति। एवं प्रकारेण यथा यथा कालवृद्धिर्भवति तद्वत् गुणानामपि परिवर्तनं भवति, स्वतः भवति। वातावरणे एव परिवर्तनम् अनुभूयते। तर्हि देशस्य कालस्य एकः प्रभावः वर्तते, एवं च अयं प्रभावः सदा सर्वदा अस्ति इति कृत्वा अस्माभिः देशकालौ संकीर्त्य इति कर्मकाण्डे प्रारम्भदशायाम् एतदर्थम् अस्माभिः उच्यते यत् तस्य प्रभावः अस्ति। यस्मिन् स्थाने स्थीयते तस्य स्थानस्य प्रभावः, यस्मिन् समये स्थीयते तस्य समयस्य तस्य कालस्यापि एकः प्रभावः भवति, किन्तु बहु सूक्ष्म प्रभावः वर्तते। तत्र अस्माकं दृष्टिः अस्ति चेदेव द्रष्टुं शक्यते, नान्यथा तु सर्वं समानम् इति अनुभूयते। सांसारिकाः सर्वेपि अनुभवं कर्तुं न प्रभवन्ति। तर्हि शनैः शनैः एतादृशे वातावरणे अर्थात् सात्विके वातावरणे स्थित्वा मनः शान्तं भवति इति अस्माभिः कदापि कल्पितमपि न स्यात्, किन्तु मनः शान्तं भवति। वातावरणस्य प्रभावः, देशस्य प्रभावः, कालस्य प्रभावः, सत्वगुणस्य प्रभावः, महापुरुषस्य सन्निधेः अयं प्रभावः। पश्चात् स्वभावः, आदौ कस्यचित् प्रभावः, पश्चात् अस्माकं स्वभावः कीदृशः तद् कालक्रमेण वयमेव द्रष्टुं शक्नुमः। तत्र वयमेव साक्षिणः। यद् पूर्वं तु मम एतादृशं चिन्तनं नासीत्, पूर्वं तु अनेन धाराप्रवाहेण कश्चित् संस्कृतं वदति चेद् तस्मिन् समये एव ज्ञानं न भवति स्म। किमर्थम् इदानीं भवति? अभ्यासेन, वैराग्येण, सत्वगुणेन, ज्ञानेन, देशेन, कालेन, महापुरुषस्य संगमेन, शास्त्राणाम् आश्रयेण, निष्ठया, सद्भावनया, प्रेम्णा, प्रेरणया,
बहूनि तत्र कारणानि स्युः, किन्तु सूक्ष्मकारणानि सन्ति। यदि अस्माभिः विचारः क्रियते चेत् ज्ञातुं शक्यते यत् पूर्वं तु मम चित्तम् एतादृशं नासीत्, इदानीं किमर्थम् एतादृशं चित्तं जातं। किन्तु अस्माकम् एकं दौर्बल्यं वर्तते, यदस्माभिः अस्माकं चित्तस्यापि निरीक्षणं न क्रियते, अभ्यासः न क्रियते। यत् पुराकाले मम वैचारिकी सृष्टिः कीदृशी आसीत्, वर्तमानकाले च मम वैचारिकी सृष्टिः कीदृशी वर्तते इति वयमेव तस्य अभ्यासं न कुर्मः। तस्य नाम तस्य चित्तस्य वा तस्याः सृष्टेः अस्माभिरेव अभ्यासः न क्रियते। यदि अभ्यासः क्रियते, यदि साक्षिभावेन एतत् सर्वम् अवलोक्यते चेत् ज्ञातुं शक्यते यदत्र परिवर्तनं तु आगतं वर्तते। किन्तु तदर्थं चित्तमपि सात्विकं भवेत् इति परमावश्यकं वर्तते। यथा रामायणे हनुमान् कथयति, भगवन्तं रामचन्द्रं स्मृत्वा दृष्ट्वा पुनश्च सः कथयति, शाखा मृगस्य शाखायाः शाखां गन्तुं पराक्रमः यत् पुनरलङ्घितुं बोधि प्रभावोऽयं प्रभो तव। अयं भवतः प्रभावः वर्तते, अर्थात् सत्त्वगुणस्य प्रभावः वर्तते। गुणातीतावस्थायाः एकः प्रभावः भवति, सत्त्वातीतायाः अवस्थायाः एकः प्रभावः भवति, सत्त्वगुणस्य एकः प्रभावः भवति। सर्वेषामपि वस्तूनां प्रभावः भवति, रजोगुणस्यापि प्रभावः भवति किन्तु राजसिकः प्रभावः, तमोगुणस्यापि प्रभावः भवतु किन्तु तामसिकः प्रभावः, तर्हि तद्वत् सत्त्वगुणस्यापि प्रभावः भवति, सात्विकः प्रभावः। किन्तु सूक्ष्मबुद्ध्या तद् अवगन्तुं शक्यते इति। पश्चात् यथा यथा मनः शान्तं भवति, बुद्धिः निर्मला भवति। महापुरुषाणाम् आश्रये यदि स्थीयते चेत् इयं बुद्धिः निर्मला भवति। अत्र पुनः कापट्यं न भवति। पश्चात् श्रीमद्भागवत महापुराणे सप्तमस्कन्धे एकं वाक्यम् आगच्छति प्रह्लादचरित्रे, उत्तमं वाक्यमस्ति। किमस्ति तद्वाक्यं? मतिश्च पुंसो वयसार्यसेवया, एतादृशं वाक्यं वर्तते। अत्र मतिः नाम बुद्धिः। कुत्रचित् पाठान्तरेण बुद्धिशब्दस्यापि प्रयोगः कृतः वर्तते। बुद्धिश्च पुंसो वयसार्यसेवया, इयं बुद्धिः निर्मला भवति वयसा, अर्थात् एकः कालः आगच्छति, परिपक्वता आगच्छति, तदानीं बुद्धिः निर्मला भवति। एवं च द्वितीयं कारणं तत्र प्रदत्तं वर्तते यत् आर्यसेवया, अर्थात् श्रेष्ठपुरुषाणां महापुरुषाणां सेवया अपि बुद्धिः निर्मला भवति, परिपक्वा भवति। बहवः उपायाः दर्शिताः सन्ति, तदर्थं बहवः श्लोकाः इदानीम् आगच्छन्ति, किन्तु अहं स्थापयामि। इदानीं स्थिराः भवन्तु, भो श्लोकाः स्थिराः भवन्तु। तर्हि गुरुशुश्रूषया विद्या पुष्कलेन धनेन वा अथवा विद्यया विद्या चतुर्थी नोपलभ्यते। तर्हि विद्यायाः आविर्भावः, सत्त्वगुणस्य आविर्भावः महापुरुषाणां सेवया सङ्गेनापि भवितुम् अर्हति। अस्माकम् अनुभवः वर्तते, अस्माकं नाम न केवलं मम अपितु भवतामपि, युष्माकमपि अनुभवः स्यात्। नाट्यगृहे स्थित्वा यदि अस्माभिः ध्यानाय प्रयासः क्रियते चेत् तत्र ध्यानं न लगति, किन्तु कुत्रचित् तीर्थे, समुद्रतटे, त्रिवेणीसङ्गमे, सोमनाथे मन्दिरे वा कुत्रचित् पवित्रे स्थाने यदि एवमेव भवतु, बहूनाम् आवागमनमस्ति, बहवः जनाः सन्ति, कोलाहलः भवति, वार्तालापः भवति, ध्वनयः सन्ति, किन्तु तथापि यदि पवित्रं स्थानमस्ति चेदस्माभिः तत्र उपविश्य यदि ध्यानाय प्रयासः क्रियते चेत् सहजतया सरलतया तद्भवति। नाट्यगृहे शान्तिः अस्ति, किन्तु तथापि तत्र कदाचित् ध्यानं न लगति, कारणं स्थानस्य प्रभावः, तत्र सत्त्वगुणः नास्ति। यदि अनुभवः न कृतः चेत् युष्माभिः अयम् अनुभवः कर्तव्यः। तर्हि शनैः शनैः मनः शान्तं भविष्यति, बुद्धिः निर्मला भविष्यति, अंतःकरणं शुद्धं भविष्यति। अंतःकरणं शुद्धं भविष्यति, पश्चात् सा एका अवस्था गमिष्यति।
सा अवस्था नाम का तर्हि सत्त्वातीता अवस्था गमिष्यति। यदि मनुष्यः सत्त्वातीतावस्थायां गच्छति वा सत्त्वातीतावस्थां गच्छति, द्वितीयापि सप्तमी अपि, पश्चात् आत्मसाक्षात्काराय एकः अवसरः समुत्पन्नः भवति। तर्हि अज्ञाननिवारणाय या यात्रा भगवत्पादैः दर्शिता वर्तते तस्याः यात्रायाः अवलम्बनम् आश्रयः अस्माभिः कर्तव्यः। येनास्य पितरो याता येन याता पितामहः। तर्हि अस्माकं पूर्वजैः अर्थात् ऋषिभिः मुनिभिः आचार्यैः सद्गुरुभिः यः मार्गः दर्शितः वर्तते तेन मार्गेण अस्माभिः गम्यते चेत् सा एव अनुभूतिः भविष्यति, या अनुभूतिः तैः सहजावस्थायां कृता वर्तते। तदर्थम् अस्माभिः आयासः प्रयासः किमपि करणीयं न भविष्यति। न करणीयः आयासः, न करणीयः प्रयासः, स्वतः भवति। कारणं तैः आश्रितः मार्गः तैः प्रदत्तः, अनेन मार्गेण गम्यतां बहु सहजतया भविष्यति। आधुनिके विद्यालये ये छात्राः पठन्ति ते विविधान् प्रयासान् कुर्वन्ति। यद् रामः रामौ रामः रामं रामौ रामान् रामेण रामाभ्यां राम इति विविधान् प्रयासान् कुर्वन्ति। किन्तु गुरुकुले स्थित्वा ये छात्राः पठन्ति तेषु छात्रेषु कश्चित् मूर्खः छात्रः भवति। सोऽपि न जानाति यद् रामशब्दः कदा कण्ठस्थी जातः, कदा कण्ठस्थीकृतः। कारणं वातावरणमेव तथा अस्ति। परस्परं छात्राः तथा तेन प्रकारेण एव प्रलपन्ति, वार्तालापं च कुर्वन्ति, वातावरणं निर्मितं भवति, तत्र गुरोः सन्निधिः भवति, एकः प्रभावः भवति, शास्त्राणां सततं सान्निध्यम् अस्ति इति कृत्वा तदा शास्त्राणि स्थिराणि भवन्ति। तर्हि सत्त्वातीतावस्था आगच्छति। एवं च यदा सत्त्वातीतावस्था आगच्छति तस्मिन् समये सत्त्वातीतायाम् अवस्थायाम् आत्मलाभः अत्र उक्तं वर्तते। अयम् एकः मङ्गलः सुमङ्गलः क्षणः तस्मिन् समये समुद्भूतः समुत्पन्नः भवति, अर्थात् आत्मसाक्षात्कारस्य एकः कालः आगच्छति। पुनरेकवारम् अहं स्मरामि श्रीरामकृष्णपरमहंसं, यत्र विवेकानन्दः एकवारमेव गतवान्, एवं च गुरोः सान्निध्यं लब्धवान्, अन्यथा साक्षात् तत्र भगवती तस्याः भगवत्याः तत् स्थानमासीत्। किन्तु भगवत्याः प्रभावेण विवेकानन्दः पुनः न गच्छति, किन्तु तत्र भगवती अस्ति, एवं च जागृतावस्थायाम् अस्ति। तद् वातावरणं यदेकं रामकृष्णपरमहंसेन यद् निर्मितमासीत् तस्य वातावरणस्य तस्य सद्गुरोः प्रभावः आसीत् इति कृत्वा सः नरेन्द्रः अर्थात् विवेकानन्दः वारं वारं तत्र गच्छति। एवं च सः स्वयं वदति, तस्य जीवनयात्रायां विवेकानन्दः लिखति, श्रीरामकृष्णपरमहंसस्य तु स्वभावः नासीत्, सः नाधिकम् अवोचत्। रामकृष्णपरमहंसः अधिकं न किमपि उक्तवान्, न किमपि लिखितवान्, किन्तु स्पर्शपूर्वकं स्मृतिपूर्वकं भावपूर्वकं योग्याय सत्पात्राय यः एकः विशिष्टः अनुभवः कारणीयः आसीत् सः अनुभवः कारितः। केचन महानुभावाः तादृशाः भवन्ति, ये न लिखन्ति न वदन्ति अपितु अनुभूतिं कारयन्ति। तेषु अन्यतमः सः महापुरुषः वर्तते श्रीरामकृष्णपरमहंसः, येषाम् अस्माभिः स्मरणं क्रियते। कारणं तत्र अयम् एकः विशिष्टः लाभः आसीत् इति कृत्वा। तर्हि तेन आत्मसाक्षात्कारस्य एकः सुमङ्गलः क्षणः आगच्छति। तर्हि भगवत्पादाः शङ्कराचार्याः कथयन्ति, रजोनिवृत्तिः तमोनिवृत्तिः सत्त्वलाभः। यदि प्रयासः कर्तव्यः अस्ति चेत् सत्त्वगुणाय प्रयासं करोतु। यदि सत्त्वगुणाय प्रयासः न कर्तव्यः भवति चेत् रजो निवृत्त्यै प्रयासः, तमो निवृत्त्यै प्रयासः चेत् सत्त्वलाभः स्वतः भविष्यति। भोजनेनापि सत्त्वलाभः भवति।
उपनिषत्सु बहवः मन्त्राः तादृशाः सन्ति यत्र उक्तं वर्तते यदि भोजनावस्थायामपि मनुष्यः सावधानः भवति चेदपि सत्त्वलाभः भवति। तर्हि अत्र उक्तं वर्तते यत् सत्त्वगुणस्य अभिवृद्धिः कर्तव्या, अभिवृद्धिः कर्तव्या वर्तते किन्तु सत्त्वगुणस्य। अस्तु, तर्हि एवं प्रकारेण इदं पद्यम् अत्र पूर्णतां गच्छति। ततश्च अग्रे भगवत्पादाः कथयन्ति प्रारब्धं पुष्यति वपुः रीतिनिश्चित्य निश्चलः धैर्यमालम्ब्य यत्नेन स्वाध्यासापनयं कुरु। इदं पद्यं वर्तते। प्रारब्धं पुष्यति वपुः इति निश्चित्य निश्चलः धैर्यम् आलम्ब्य यत्नेन स्व अध्यास अपनयं कुरु इति पूर्ववत्। इयं ध्रुवा पंक्तिः वर्तते एतस्य प्रकरणस्य। अत्र ये श्लोकाः सन्ति तत्र इयम् एका ध्रुवा पंक्तिः अर्थात् ध्रुववाक्यं। किं वाक्यं? स्वाध्यासापनयं कुरु इति। तर्हि अत्र पुनः एतस्मिन् श्लोके भगवत्पादानां का प्रेरणा, किं मार्गदर्शनं, कः उपदेशः अस्माभिः सावधानेन श्रोतव्यः। भवतु पूर्णः न भविष्यति श्लोकोऽयं, किन्तु प्रारब्धं वपुः पुष्यति बहु महत्वपूर्णं वाक्यमस्ति, बहु महत्वपूर्णं वाक्यम्। अर्थात् परमात्मना इदं शरीरं प्रदत्तं वर्तते चेद् अनेन शरीरेण एतस्य शरीरस्य प्रारब्धमपि अस्ति इति कृत्वा शरीरस्य पोषणं तु स्वतः भविष्यति। भारतदेशे बहवः दरिद्राः, बहवः सन्तः, बहवः ज्ञानिनः, बहवः उपासकाः, बहवः साधवः कुत्रापि व्यवसायं कर्तुम् उद्योगं कर्तुं न गच्छन्ति। तथापि भोजनाच्छादने चिन्तां वृथा कुर्वन्ति वैष्णवाः यो हि विश्वम्भरो देवः स भक्तान् किमुपेक्षते। अनेन श्लोकेन एकम् इदं स्पष्टं भवितुम् अर्हति। अर्थात् शरीरम् अस्ति, पोषणं भविष्यति। शङ्काभिः सर्वमाक्रान्तं जलमन्नं च भूतले प्रवृत्तिः क्वनु कर्तव्या जीवितव्यं कथं नु वा। खगाः पक्षिणः सन्ति, भोजनं प्राप्नुवन्ति, जलं प्राप्नुवन्ति। पशवः सन्ति, यथा कथमपि ते भोजनं प्राप्नुवन्ति, जलं प्राप्नुवन्ति। अर्थात् शरीरं लब्ध्वा, भवतु अस्माभिः लब्धं नास्ति, परमात्मना दत्तम् अस्ति, किन्तु अस्माकं पूर्वजन्मनाम् इदं प्रारब्धं यदस्माभिः शरीरं प्राप्तं। तर्हि शरीरं प्राप्तं चेत् प्रत्येकं शरीरेण सह तस्य प्रारब्धं भवति, तस्य भाग्यं भवति। तेन भाग्येन तस्य शरीरस्य पोषणं भवति। अस्माभिः विचार्यते न मया उद्योगः कर्तव्यः भविष्यति, व्यवसायः कर्तव्यः भविष्यति, तेन अर्थोपार्जनं भविष्यति, तेन अर्थोपार्जनेन एतस्य शरीरस्य लालनं पालनं पोषणं कर्तुम् अहं प्रभवामि। पश्चात् मम गृहे अन्नमागमिष्यति, कार्यकराः कार्यं कर्तुं समागमिष्यन्ति, भोजनं पक्त्वा ते दास्यन्ति, पश्चादहं भोक्ष्यामि, तेन मम एतस्य शरीरस्य पोषणं भविष्यति। तेन पोषणं न भवति, प्रारब्धं वपुः पुष्यति। भगवत्पादैः एकेन वाक्येन उक्तं यत् शरीरमस्ति चेद् अनेन शरीरेण यावत् त्वया भोक्तव्यमस्ति तस्य भोजनस्य परमात्मना आदौ व्यवस्था कृता वर्तते, पश्चात् शरीरं दत्तमस्ति। वयं न जानीमः अस्माकं शरीरं भूतले आगतं तत्पूर्वमेव एतस्मै शरीराय कियदन्नम् आवश्यकमस्ति तावदन्नस्य व्यवस्थां कृत्वा एव परमात्मना शरीरं प्रेषितं वर्तते। अर्थात् अस्माकम् आगमनात् प्राक् परमात्मना जलस्य अन्नस्य या व्यवस्था करणीया आसीत् सा व्यवस्था तेन आदौ कुरुता, पश्चात् शरीरं प्रदत्तम्। अतः कथनस्य तात्पर्यं शरीरस्य बहु चिन्ता न कर्तव्या। कारणं प्रारब्धं पुष्यति, प्रारब्धं भाग्यं दैवं
दिष्टि बहवः शब्दाः सन्ति। तेन प्रारब्धेन तेन भाग्येन एतस्य शरीरस्य पोषणं तु भविष्यति। यदि चिंता क्रियते चेदपि भविष्यति। अस्माभिः अनुभूतं वर्तते यत् कोरोना काले ये भवने आसन् तेषु अयं रोगः प्रविष्टः, किन्तु बहिः मार्गे ये सुप्ताः आसन् एवमेव येषां जीवनमासीत् ते स्वस्थाः आसन्। किमर्थं? प्रारब्धं पुष्यति वपुः। तेषां शरीराणां पोषणं तेषां भाग्येन कृतम्। अस्माकं शरीरस्य पोषणम् अस्माकं भाग्यं करोति। कथनस्य तात्पर्यं शरीरस्य पोषणं भाग्येन भविष्यति, तदर्थम् अस्माभिः प्रयत्नः कर्तव्यः नास्ति, पुरुषार्थः कर्तव्यः नास्ति, स्वतः भविष्यति। कथनस्य तात्पर्यम् अत्र निगूहितार्थः कः वर्तते तस्मिन् वाक्ये? शरीरस्य चिन्तां त्यज, एतदेव तात्पर्यम्। एतदेव तात्पर्यम्। शरीरस्य कार्यं शरीरं करिष्यति, किन्तु शरीरस्य कार्यं शरीरं करिष्यति इति दृढं कर्तुं सिद्धं कर्तुम् अत्र एकः शब्दः स्थापितः, प्रारब्धम्। प्रारब्धकर्मबलवन्मुनयो वदन्ति। वैद्या वदन्ति कफपित्तमरुदविकारान् ज्योतिर्विदो ग्रहगतिं परिवर्तयन्ति। भूताभिसंग इति भूतविदो वदन्ति प्रारब्धकर्मबलवन्मुनयो वदन्ति। तर्हि अस्माकं शास्त्रेषु प्रारब्धस्य महिमा गीतः अस्ति। भाग्ये अस्माकं विश्वासः वर्तते इति कृत्वा अत्र भगवत्पादैः उक्तं यत् श्रीमद्भागवत महापुराणस्य 11 स्कन्धेपि आगच्छति एकः प्रसङ्गः। तर्हि भाग्योदयेन बहुजन्म समरजितेन श्रीमद्भागवतस्य महात्म्ये पुनः भाग्यविषये उक्तम्। अर्थात भाग्यं भाग्यं प्रारब्धं प्रारब्धं दिष्टि दिष्टि एवं प्रकारेण विधिः बहवः शब्दाः सन्ति, किन्तु शरीरस्य पोषणाय भाग्यं पर्याप्तमस्ति। तदर्थम् अस्माभिः किमपि अन्यत् करणीयं नास्ति। इदमेव एकं वाक्यम् अद्य अस्माभिः स्थिरं कर्तव्यम्। अस्तु, कालः सञ्जातः इति कृत्वा अयं जनः अत्र विरमति। पुनश्च इदं व्याख्यानम् अस्माभिः भगवच्चरणौ समर्प्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।